ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशं अनेकदन्तं भक्तानां एकदन्तमुपास्महे। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसाधनम्। ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैर्यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैर्यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आपमापामपः सर्वाः अस्मादस्मादितो मुदः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करद्धिया वायुवस्वारश्मिपतयः मरीचात्मानो अद्रुहः देवीर्भुवनसूवरीः पुत्रवत्वाय मे सुत महानाम्नीर्महामानाः महसो महसस्वः देवी पर्जन्यसूवरीः पुत्रवत्वाय मे सुत अपासुष्टिमपारक्षः अपासुष्टिमपारघम् अपा आघ्रामपशावर्तिम् अपदेवीरितोहितां वज्रं देवीरजिताघुश्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशथ शिवानः सन्तमा भवन्तु दिव्या आपवोषतयः सुमृडीका सरस्वती माते व्योमसन्दृशी। श्रुतिप्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विदास्यते सूर्यो मरीचिमादत्ते सर्वस्माद्भुवनादधि तस्याः पाकविशेषेण श्रुतं कालविशेषणं नदीव प्रभवात् काचित् अक्षय्या आस्यन्दते यदा तान्नद्योऽपि समायन्ति सूरुः सती न निवर्तते एवं नानासमुत्थानाः कालाः संवत्सरगश्रिताः अनुसश्च महसश्च सर्वे समवयन्त्रितं सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते अधिसंवत्सरं विद्यातु तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढप्रदुष्यते संवत्सरप्रत्यक्षेण नादिसत्त्वप्रदुष्यते पठरो विक्लिदपिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते एकगुंहिशिरो नानामुखे कृत्स्नं तदुतलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितं त्वेव दिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोपार्श्वयोः तस्यैषा भवति सुक्रन्ते अन्यद्यजतन्ते अन्यतु विषुरूपे अहनीद्यौरिवासि विश्वायिमाया अवशिस्वधावः भद्राते पूषन्निहरातिरस्त्विति नात्र भुवनं न पूषा न पशवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यातु एतद्वै संवत्सरस्य प्रियतमगुं रूपं
योऽस्य महानद्द उत्पश्यमानो भवति इदं पुण्यं कुरुष्वेति तमाहरणं दध्यातु साकञ्जानागुं सप्ततमाहुरेकजं षडुध्यमा ऋषयो देवजा इति तेषामिष्टानि विहितानि धामसः स्तात्रे रेजन्ते विकृतानि रूपसः को नु मर्या अमिदितः सखा सखायमब्रवीतु जहाको अस्मदीशते यस्तित्याजसकिविदगुं सखायं न तस्य वाच्यपि भागो अस्ति यदीगुं शृणोत्यलखगुं शृणोति न हि प्रवेदसुकृतस्य पन्दामिति ऋतुर्ऋतुनानुद्यमानः विननादाभिदावः षष्टिश्चत्रिगुंसकावल्गाः शुक्लकृष्णौ च साष्टिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमस्मृतः अमुनाधयतेत्यन्यानु अमोघुश्च परिरक्षतः एतावाच प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयातु प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः ऋतूनान्तन्निबोधतां शुक्लवासा रुद्रगणः ग्रीष्मेणावर्तते सः निजहन् पृथिवीगुं सर्वां ज्योतिषा आप्रथिक्येन सह विश्वरूपाणि वासागुंसि आदित्यानान्निबोधतां संवत्सरीणं कर्मफलं वरुषाभिर्तदतागुं सः अदुःखो दुःखशिक्षुरिव तद्मापीत इव दृश्यते शीतेना आव्यदयन्निव रुरुदक्ष इव दृश्यते साधयते ज्वलतश्चैव श्याम्यतश्चास्य शिक्षुषि या वै प्रजा भृगुष्यन्ते संवत्सरात्ता भृगुष्यन्ते या प्रतितिष्ठन्ति संवत्सरेता प्रतितिष्ठन्ति वर्षाभ्य इत्यर्थः अक्षिदुःखोऽत्यतस्यैव विप्रसन्ने कनीनिके आङ्क्ते चाध्यनन्नास्ति ऋभूणा आन्तन्निबोधताम् कनकाबाणि वासागुंसि अहतानि निबोधताम् अन्नमस्नीतमुर्ज्मीताम् अहं वो जीवनप्रदः एतावाच प्रयुज्यन्ते शरद्यत्रोपदृश्यते अभिदोन्वन्तो विघ्नन्त इव वातवन्तो मरुद्गणाः अमुतो जेतुमिषुमुखमिव सन्नद्धाः सह ददृशेः अपद्वस्तैर्वस्तिवर्णैरिव विशिकासक्कपर्धिनः अक्रुद्धस्य योऽस्यमानस्य क्रुद्धस्येव लोहिणीं ये मतच्चक्षुषी विद्यातु अक्ष्णयो ओहक्षिपणोरिव दुर्भिक्षं देवलोकेषु मनूनामुदकं गृहे एतावाच प्रवदन्तीः वैद्युतो यान्ति सैशिरीः ता अग्निपवमाना अन्वैक्षत इह जीविकामपरिपश्यन्नु तस्यैषा भवति इहेहवस्वतपसः मरुतः सूर्यत्वचः शर्मसप्रदा आवृणे अतिताम्रानिवासागुंसि अस्टिवज्निशतघ्निचा विश्वे देवा विप्रहरन्ति अग्निजिह्वा असश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृकच्चन विद्यते दिव्यस्यैकादनुरात्निः पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्ध्यामसिनः स्वयं तदिन्द्रधनुरित्यज्यम् अभ्रवर्णेषु चक्षते एतदेव शय्योर्भार्हस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरात्निः शिरवुत्पिपेषा सप्रवर्ग्यो भवतु तस्माद्यः सप्रवर्ग्येन यज्ञेन यजते रुद्रस्य सशिरप्रददाति नैनगुं रुद्र आरुको भवति य एवं वेद अत्योर्ध्वाक्षोतिरश्चातु शिशिरप्रदुष्यते नैव रूपन्न वासागुंसि न चक्षुप्रतिदृश्यते अन्योन्यन्तु न हि गस्रातः स्रस्तद्देवलक्षणं लोहितोऽक्षिशार्शीर्ष्णिः सूर्यस्योदयनं प्रति त्वं करोषिण्यञ्जलिकां
त्वं करोषि निजानुकामेऽन्यञ्जलिकाम् अमीवाचमुपासतामिति तस्मै सर्वऋतवो नमन्ते मर्यादाकरत्वात् प्रपुरोधां ब्राह्मण आप्नोति य एवं वेद सकलु संवत्सर एतैः सेनानीभिः सह इन्द्राय सर्वान् कामान् अभिवहति सद्रप्सः तस्यैषा भवति अवद्रप्सो अगुं सुमतिमतिष्ठतु इयानकृष्णो दशभिः सहस्रैः आवर्तमिन्द्रः सच्याधमन्तम् उपस्नुहिनं नृमणामदध्रामिति एतयैवेन्द्रः सलावृक्ष्या सह असुरान् परिवृच्छति पृथिव्यगुं सुमति तामन्ववस्थितः संवत्सरो दिवञ्च नैनं विदुषाचार्या अन्ते वासिनौ अन्योन्यस्मै द्रुह्यातां यो द्रुह्यति प्रस्यते स्वर्गाल्लोकात् युत्ऋतुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अदवोर्ध्वगुं सनिर्वचनाः आरोगो भ्राजपटरपतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मै सर्वे दिवमातपन्ति ऊर्जन्तुहाना अनपस्फुरन्त इति कस्यपोष्ठमः समहामेरुन्न जहाति तस्यैषा भवति यत्ये शिल्पं कस्य परोचनावतु इन्द्रियावत्पुष्कलं चित्रभाणु यस्मिन् सूर्या अर्पिता सप्तसाकं तस्मिन् राजानमधिविश्रयेममिति ते अस्मै सर्वे कस्यपा ज्योतिर्लभन्ते तान् सोमः कस्यपादधि निर्धमति प्रस्ताकर्मकृति वैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्याः प्राणाः सूर्या इत्याचार्याः अपश्यमहमेधाः सप्तसूर्यानिति अपश्यमहमेधान् सप्तसूर्यानिति पञ्चकर्णो आस्यायनः सप्तकर्णश्च प्लाक्षिः अनुस्रविक एव नौ कश्यप इति उभौ वेद इते न हि सेकुमिव महामेरुं गन्तुम् अपश्यमहमेधः सूर्यमण्डलं परिवर्तमानं कार्यप्राणत्रातः गच्छन्तमहामेरुम् एकञ्चाजहतं भ्राजपर्वपतङ्गानिहनि तिष्ठन्नातपन्ति तस्मादिह तप्त्रितपाः अमुत्रेतरे तस्मादिह तप्त्रितपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेति पतिभिर्दक्षिणावाणु ते अस्मै सर्वे घृतमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तद्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नानासूर्याः सप्तहोताररुद्विजः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः दिग्भ्राजऋतून् करोति एतयैवावृता सहस्रसूर्यताय इति वैशम्पायनः तस्यैषा भवति यद्ध्याव इन्द्रते शतगुं शतं भूमिः उत स्युः नत्वा वज्रं सूर्याः अनुनजातमष्टरोदसी इति नानालिङ्गत्वार्दूनां नानासूर्यत्वम् अष्टौ तु व्यवचिता इति सूर्यमण्डलान्यष्टातवोर्ध्वं तेषामेषा भवति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्तु सश्चेति क्वेदमभ्रन्निविशते क्वायगुं संवत्सरो मिदः क्वाह क्वेयं देवरात्रि क्वमासा ऋतवस्रिताः क्वमासा ऋतवस्रिताः अर्धमासा मुहूर्ताः निमेषास्तुष्टिभिः सह क्वेमा आपो निविशन्ते यदीतो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्रा आण्यपप्रवध्यन्ते
विद्युः सूर्ये समाहिता अनवर्णे इमे भूमिं इयं चासौ च रोदसी हिग्स्वितत्रान्तराभूतं येने मे विद्रुते बुभे विष्णुना विद्रुते भूमिम् इति वत्सस्य वेदनां इरावती धेनुमतिः भूतं सूयवसनी मनुषे दशस्यै विष्टब्नाद्रोदसी विष्णवेते दाधद्पृथिवीमभितो मयूकैः किं तद्विष्णोर्बलमाहुः का दीप्तिः किं परायणम् एको यद्दारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्दारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणं पृच्छामि त्वा परं मृत्युम् अवमं मध्यमं चतुं लोकं च पुण्यपापानाम् एतत्पृच्छामि सम्प्रति अमुमाहुः परं मृत्युं पवमानन्तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगाः परं मृत्युं पापाः सय्यन्ति सर्वदा आभोगास्त्वेव सय्यन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः तन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्ता सतो गृहाणु कस्यपादिदिताः सूर्याः पापा निर्घ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्रन्यस्यन्ते वासवैः ते शरीरा प्रपद्यन्ते यदा पुण्यस्य कर्मणः अपान्यपादकेशासः तत्र ते यो निजा जनाः मृत्वा पुनर्मृत्युमापद्यन्ते अध्यमानाः स्वकर्मभिः अशातिकाकृमय इव ततः पूयन्ते वासवैः अपैतं मृत्युञ्जयति य एवं वेद सकल्वैवं विद्ब्राह्मणः दीर्घश्रुत्तमो भवति कस्य पश्यातिथि सिद्धगमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः ऋषिर्ह दीर्घश्रुत्तमः इन्द्रस्य घर्मो अधितिरिति कस्य पप्पस्य को भवति यः सर्वं परिपश्यतीति सौक्ष्म्यातु अदाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् योद्युस्मज्जुहुराणमेनः भूयिष्ठान्ते नम मुक्तिं विदेमेति अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पङ्क्तिरादाश्च सप्तमः विसर्पेवाष्टमोऽग्नीनाम् एतेष्ठौ वसवः क्षिता इति यदद्वेवाग्निरश्चिर्वर्णविशेषाः नीलाश्च पीतकाश्चेति अदवायोरेकादशपुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमाणा व्यवधाताः याश्च वैशुकि वैद्युताः रजता परुषा श्यामाः कपिला अतिलोहिताः ऊर्ध्वा औपतन्ताश्च वैद्युत इत्येकादश नैनं वैद्युतो हि नस्ति य एवं वेद स होवाच व्यासपाराशर्यः व्युद्युद्वदमेवाहं मृत्युमयीच्छमिति नत्वकामगुं हन्ति य एवं वेद अथ गन्धर्वगणाः स्वानभ्राटु अङ्गारिर्भम्बारिः अस्तस्सु हस्तः कृशाणुर्विश्वावसुः मूर्धन्वान् सूर्यवच्छाः कृतरित्येकादश गन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवाघरगिरः नैनङ्गरो हि नस्ति य एवं वेद गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी
सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अधनिगतव्याख्याताः तानुनुक्रमिष्यामः वराहवस्वतपसः व्युद्युन्महसो धूपयः स्वापयो गृहमेधाश्चेत्येते येषे मेषिमि विद्विषः पर्जन्याः सप्तपृथिवीमपि वर्षन्ति वृष्टिभिरिति एतयैव विभक्तिविपरीताः सप्तभिर्वातैरुदीरिताः अमूल्लोकानपि वर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाभिः भूमिं पर्जन्या जन्वन्ति दिवं जन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्वता जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तुप्तासः ब्रह्मणा वीर्यावता शिवानप्रदिशो दिशः तच्चय्योरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे चञ्चतुष्पदे सोमपा असोमपा इति निगतव्याख्याताः सहस्रवृदयं भूमिः परं व्योमसहस्रवृतो अस्विना बुज्यूना सत्या विश्वस्य जगतस्पति जाया भूमिपतिर्व्योमा वितुनन्ता अतुर्यदुः पुत्रो बृहस्पतिरुद्रः सरमा इति स्त्रीपुवम् शुक्रं वा मन्यद्यजतं वा मन्यतु विसुरूपे अहनेद्यौरिवस्तः विश्वाहि माया अवदस्वदावन्तौ भद्रा वा आं पोषणा विहरातिरस्तु वासा आत्यौ चित्रौ जगतो निदानौ द्या वा भूमि शरदः सगुं सखायौ तावस्विना रासभा आस्वाहवं मे सुबस्पति आगतघुं सूर्यया सह तिग्रोहबुज्जुमस्विनोदमेघे रयन्न कश्चिन्ममृवाम् अवाह तमोहतुर्नौभिरा आत्मन्वतेभिः अन्तरिक्षपृड्भिरबोधकाभिः तिस्रः क्षपस्त्ररः तिव्रजद्भिः नासत्यावुज्जुमुहतुः पतङ्गैः समुद्रस्य तन्वन्नार्ध्रस्य पारे त्रिभिरथैः शतपद्भिः षडस्वैः सवितारं वितन्वन्तम् अनुबध्नाति साम्भरः आपपूरुषं भरश्चैव सवितारे पशो भवतु त्रिगुंसुतृप्तं विदित्वैव बहुसोमगिरं वसि अन्वेति तुग्रोवक्रियान्तम् आयसूयान् सोमतृप्सुषु ससङ्ग्रामस्तमोऽध्योत्योतः वाचोघाप्यपाति ततु तद्गोभिस्तवात्येत्यन्ये रक्षसारन्विताश्च ये अन्वेति परिवृत्यास्तः एवमेतौस्थो अश्विना ते एतेऽध्युपृथिव्योः अहरहर्गर्भं दधाधे तयोरेतौ वस्सावहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वस्सौ अग्निश्चादित्यश्च अग्नेर्वस्सः श्वेत आदित्यः अन्योऽग्निः ताम्रो अरुणः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वस्सौ वुत्रश्च वैद्युतश्च अग्नेर्वुत्रः वैद्युत आदित्यस्य ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वस्सौ उष्मासनीहारश्च वृत्रस्योष्मा वैद्युतस्य नीहारः तौ तावेव प्रतिपद्येते सेयगुं रात्रिगर्भिणी पुत्रेण संवसति तस्या वा एतदुल्भणं यद्रात्रौ रश्मयः यदा गोर्गर्भिण्या वुल्भणम् एवमेतस्या वुल्भणं प्रजयुष्णुप्रजया च पशुभिश्च भवति य एवं वेद एतमुद्यन्तमपि यन्तं चेति आदित्यपुण्यस्य वत्सः अथ पवित्राङ्गिरसः
पवित्रवन्तः परिवाजमासते पितैषां प्रत्नो अभिरक्षति व्रतं महःसमुद्रं वरुणस्थिरो दधे धीरा इच्छे कुरुद्धनुरेश्वारभम् पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः असप्ततनोर्नतधामो अश्नुते श्रुता स यद्वहन्तस्तः समासत् श्रुता स विद्वहन्तस्तः समासत ब्रह्मादेवानाम् असतः सद्येततक्षुः ऋषयः सप्तात्रिश्च यतु ऋषयः सप्तात्रिश्च यतु सर्वे त्रयो अगस्त्यश्च नक्षत्रैः सङ्कृतो वसन्नु अदसवितुस्यावास्वस्यावर्तिकामस्य अमीयरुक्षा निहता स उच्च नक्तं ददृशे कुहसिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विशिकाशश्चन्द्रमा नक्षत्रमेसि विशिकाशश्चन्द्रमा नक्षत्रमेति तस्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयातु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधा तमं तुरम्भगस्य धीमहि अपागूहत सवितातृभीनो सर्वान् दिवो अन्दसः नक्तन्तान्यभवन्दृशे अस्त्वस्ना सम्भविष्यामः नाम नामैव नाम मे न पुंसकं पुमाग्यस्त्रस्मि स्थावरोऽस्म्यदजङ्गमः यजेयक्षिहष्टाहे च मया भूतान्ययक्षत पशवो मम भूतानि अनुबन्धोऽस्म्यहं विभुः स्त्रियः सतीः तावुमे पुगुंस आहुः पश्य दक्षान्वान्न विचेतदन्तः कविर्यः पुत्रः स इमाचिकेत यस्ताविजानाः सवितुः पिता सतु अन्धो मणिमविन्धतु तमनङ्गुलिरावयतु अग्रीवप्रत्यमुञ्चतु तमजिह्वा असश्चत ऊर्ध्वमूलमवाक्चाकं वृक्षयो वेद सम्प्रति न स जातु जनः सद्दध्यातु मृत्युर्मामारयादितिः असितगुं रुदितं गीतं वीणापनपलासितं मृतं जीवं च यत्किञ्चित् अङ्गानि स्नेव विद्धि ततु अत्रुस्य गत्रुस्य ध्यायतु अस्माज्जाता मे विदूचरन्नु पुत्रो निरृत्या वै देहः अचेतायश्च चेतनः सतं मणिमविन्दतु सोऽनङ्गुलिरावयतु सोऽग्रीवप्रत्यमुञ्चतु सोऽजिह्वो असश्चत नैतमृषिं विदित्वा नगरं प्रविशेतु यदि प्रविशेतु विदौ चरित्वा प्रविशेतु तत्सम्भवस्य व्रतम् आतमग्नेरदन्तिष्ठा एकाश्वमेकयोजनम् एकचक्रमेकधुरं वातध्राजिगतिं विभो नरिष्यति नौ व्यदते नास्याक्षो यातु सज्जति यच्वेतान् रोहितागुश्चाग्नेः हृदे युक्त्वादितिष्ठति एकया च दशभिश्च स्वभूते द्वाभ्यामिष्ठये विगुंसत्या च त्रिशिभिश्च भासे त्रिगुंसका च नुयद्भिर्वाय विहता विमुञ्चा आतनुष्व प्रतनुष्व उद्धमाधमसन्धमाम् आदित्ये चन्द्रवर्णानां गर्भमादेहि यः पुमान् इतः सिक्तगुं सूर्यगतं चन्द्रमसेरसङ्कृधि वारादञ्जनयाग्रेऽग्निं ययेको रुद्रमुच्यते असङ्ख्याताः सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत आमन्द्रैरिन्द्रहरिभिः याहि मयूररोमभिः मात्वा केचिन्निये मुरिन्नपासिनः ददन्वेवता इहि मामन्द्रैरिन्द्रहरिभिः यामि मयूररोमभिः मामा केचिन्निये मुरिन्नपासिनः निदन्वेवताम् इमीम् अणुभिश्च महद्भिश्च निगृह्स्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्राया हि सहस्रयुः अग्निर्विभ्रास्तिवसनः वायुस्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योगुं सुब्रह्मण्योगुं सुब्रह्मण्यो इन्द्रागश्च हरिव आगश्च मेधातिथेः मेषवृषणस्वस्य मेने कौरावस्कन्दिर्नहल्यायै जारां
कौशिकब्राह्मणगौतमब्रुवाणाम् अरुणास्वा इहागताः वसवपृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जयतवेदाश्चेत्येते ताम्रास्वा आस्ताम्ररदाः ताम्रवर्णास्तदासिताः दण्डहस्ताः इतो रुद्राः पराङ्गताः उक्तगस्तानं प्रमाणं च पुरयिता बृहस्पतिश्च सविता च विश्वरूपैरिहागतां रदेनोदकवर्त्मनाम् अप्सुसा इति तद्वयोः उक्तो वेशो वासागुंसशां कालावयवानामृतप्रतीज्यां वासात्या इत्यस्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठो रोहिणो मीमागुंसां चक्रे तस्यैषा भवति वास्रेव विद्युतिति ब्रह्मण उदरणमसि ब्रह्मण उदीरणमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्थरणमसि अष्टयोनीमष्टपुत्राम् अष्टपत्नीमिमां महीम् अहं वेदन मे मृत्युः न च मृत्युरगाहरतु अष्टयोऽन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेदन मे मृत्युः न च मृत्युरगाहरतु अष्टयोनीमष्टपुत्राम् अष्टपत्नीममोन्दिवम् अहं वेदन मे मृत्युः न च मृत्युरगाहरतु सूत्रमाणं महीमूषु अदितिर्ध्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वपरीं देवाम् उपप्रैः सप्तभिः परामार्ताण्डमास्यतु सप्तभिः पुत्रैरदितिः उपप्रैर्पूर्व्यं युगं प्रजायै मृत्यवे ततु परामार्ताण्डमाभरदिति ताननुक्रमिष्यामः मित्रश्च वरुणश्च धाता च आर्यमा च अगुंसश्च भगश्च इन्द्रश्च विवस्वागुश्चेत्येते हिरण्यगर्भो हगुंसः सुशिषतो ब्रह्मजज्ञानं तदित्पदमिति गर्भप्राजापत्यः अदपुरुषः सप्तपुरुषः योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजायामापसूनां मम प्राणायोदगाः असौ योऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामापसूनां मम प्राणानादायास्तङ्गाः असौ य आपूर्यते स सर्वेषां भूतानां प्राणैरापूर्यते मामे प्रजायामापसूनां मम प्राणैरापूरिष्टाः असौ योपक्षीयते स सर्वेषां भूतानां प्राणैरपक्षीयते मामे प्रजायामापसूनां मम प्राणैरपक्षेष्ठाः अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सर्पन्ति च मामे प्रजायामापसूनां मम प्राणैरपसृपतमो सृपत इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सर्पन्ति च मामे प्रजायामापसूनां मम प्राणैरपसृपतमो सृपत इम ऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सर्पन्ति च मामे प्रजायामापसूनां मम प्राणैरपसृपतमो सृपत अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति सर्पति च मामे प्रजायामापसूनां मम प्राणैरपसृपमो सृप इदमहः सर्वेषां भूतानां प्राणैरपप्रसर्पति सर्पति च मामे प्रजायामापसूनां मम प्राणैरपसृपमो सृप इयगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति सर्पति च मामे प्रजायामापसूनां
माम प्राणैरपसृपमोऽसृपा ॐ भूर्भुवस्वः एतद्धो मिथुनं माणो मिथुनगुं रेढ्वम् अदादित्यस्यास्तपुरुषस्य वसूनामादित्यानागस्ताने स्वतेजसाभाणि रुद्राणामादित्यानागस्ताने स्वतेजसाभाणि आदित्यानामादित्यानागस्ताने स्वतेजसाभाणि सतागुं सत्यानाम् आदित्यानागस्ताने स्वतेजसाभाणि अभिधोन्वतामभिघ्नतां वातवतां मरुताम् आदित्यानागस्ताने स्वतेजसाभाणि ऋभूणामादित्यानागस्ताने स्वतेजसाभाणि विश्वेशा आन् देवानाम् आदित्यानागस्ताने स्वतेजसाभाणि संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वतेजसाभाणि ॐ भूर्भुवस्वः रश्मयो वो मिथुनं माणो मिथुनगुं रेढ्वम् आरोगस्य स्थाने स्वतेजसाभाणि भ्राजस्य स्थाने स्वतेजसाभाणि पटरस्य स्थाने स्वतेजसाभाणि पतङ्गस्य स्थाने स्वतेजसाभाणि स्वर्णरस्य स्थाने स्वतेजसाभाणि ज्योतिषीमतस्य स्थाने स्वतेजसाभाणि विवासस्य स्थाने स्वतेजसाभाणि कश्यपस्य स्थाने स्वतेजसाभाणि ॐ भूर्भुवस्वः आपो वो मिथुनं माणो मिथुनगुं रेढ्वम् अदवायोरेकादशपुरुषस्यैकादशस्त्रीकस्यां प्रभ्राजमानानागुं रुद्राणागस्ताने स्वतेजसाभाणि विपदातानागुं रुद्राणागस्ताने स्वतेजसाभाणि वासुकि वैद्युतानागुं रुद्राणागस्ताने स्वतेजसाभाणि रजतानागुं रुद्राणागस्ताने स्वतेजसाभाणि परुषाणागुं रुद्राणागस्ताने स्वतेजसाभाणि श्यामानागुं रुद्राणागस्ताने स्वतेजसाभाणि कपिलानागुं रुद्राणागस्ताने स्वतेजसाभाणि अतिलोहितानागुं रुद्राणागस्ताने स्वतेजसाभाणि ऊर्ध्वानागुं रुद्राणागस्ताने स्वतेजसाभाणि औपतन्तानागुं रुद्राणागस्ताने स्वतेजसाभाणि वैद्युतानागुं रुद्राणागस्ताने स्वतेजसाभाणि प्रभ्राजमानीनागुं रुद्राणीनागस्ताने स्वतेजसाभाणि विपदातीनागुं रुद्राणीनागस्ताने स्वतेजसाभाणि वासुकि वैदितीनागुं रुद्राणीनागस्ताने स्वतेजसाभाणि रजतानागुं रुद्राणीनागस्ताने स्वतेजसाभाणि परुषाणागुं रुद्राणीनागस्ताने स्वतेजसाभाणि श्यामानागुं रुद्राणीनागस्ताने स्वतेजसाभाणि कपिलानागुं रुद्राणीनागस्ताने स्वतेजसाभाणि अतिलोहितीनागुं रुद्राणीनागस्ताने स्वतेजसाभाणि ऊर्ध्वानागुं रुद्राणीनागस्ताने स्वतेजसाभाणि औपतन्तीनागुं रुद्राणीनागस्ताने स्वतेजसाभाणि वैद्युतीनागुं रुद्राणीनागस्ताने स्वतेजसाभाणि ॐ भूर्भुवस्वः रूपाणि वो मिथुनं माणो मिथुनगुं रेढ्वम् अदाग्नेरष्टपुरुषस्य अग्ने पूर्वदिश्यस्य स्थाने स्वतेजसाभाणि जातवेदस उपदिश्यस्य स्थाने स्वतेजसाभाणि सहोजसो दक्षिणदिश्यस्य स्थाने स्वतेजसाभाणि अजिरा प्रभव उपदिश्यस्य स्थाने स्वतेजसाभाणि वैश्वानरस्य परदिश्यस्य स्थाने स्वतेजसाभाणि नर्यापस उपदिश्यस्य स्थाने स्वतेजसाभाणि पंक्तिरादस उदग्दिश्यस्य स्थाने स्वतेजसाभाणि विसर्पिन उपदिश्यस्य स्थाने स्वतेजसाभाणि ॐ भूर्भुवस्वः दिशो वो मिथुनं माणो मिथुनगुं रेढ्वम् दक्षिणपूर्वस्यां दिशि सर्पी नरकः तस्मान्न परिपाहि दक्षिणपरस्यां दिश्य विसर्पी नरकः तस्मान्न परिपाहि उत्तरपूर्वस्यां दिशि विषादी नरकः तस्मान्न परिपाहि उत्तरपरस्यां दिश्य विषादी नरकः तस्मान्न परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि च तक्रतविद्येते इन्द्रघोषावो वसुभिः पुरस्तादुपददतां मनोजवसो वप्युत्रुभिर्दक्षिणत उपददतां प्रचेतावो रुद्रैः पश्चादुपददतां विश्वकर्माव आदित्यैरुत्तरत उपददतां त्वष्टावो रूपैरुपरिष्टादुपददतां संज्ञानं वः पश्चादितीम् आदित्यः सर्वोऽग्निपृथिव्यां वायुरन्तरिक्षे सूर्यो दिवीं चन्द्रमा दिक्षु नक्षत्राणि स्वलोके
एवाह्येवाम् एवाह्यग्निम् एवाहि वायुम् एवाहि इन्द्रम् एवाहि पूषन् एवाहि देवाः आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धियां वायुवस्वारश्मि पतयः मरीचात्मानो अद्रुहः देवेर्भुवनसूवरीः पुत्रवत्वायमे सुतां महानाम्नेर्महामानाः महसो महसस्वः देवेः पर्जन्यसूवरीः पुत्रवत्वायमे सुताम् अपासृष्टिमपारक्षः अपासृष्टिमपारघम् अपा आघ्रामपचावर्तिम् अपदेवीरितोहितां वज्रं देवीरजितागुश्चां भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोद्वमुदीशतां भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु केतवो अरुणासश्चां ऋषयो वातरसेनाः प्रतिष्ठागुं शतदाहीं समाहितासो सहस्रदायसं शिवानः सन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशीं योपां पुष्पं वेदां पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेदाम् आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेदाम् आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेदाम् आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेदाम् आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेदाम् आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेदाम् आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेदाम् आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेदां योऽप्सुनावं प्रतिष्ठितां वेदां प्रत्येव तिष्ठति इमे वै लोका अप्सु प्रतिष्ठिताः तदेशाभ्यनोक्ताम् अपागुं रसमुदयगुं सन्नं सूर्ये शुक्रगुं समाभृतम् अपागुं रसस्य यो रसः तं वो गृह्णाम्युत्तममिति इमे वै लोका अपागुं रसः ते मुस्मिन्नादित्ये समाभृताः जानुदग्निमुत्तरवेदें खात्वा अपां पूरयित्वा गुल्पदग्नम्
पुष्करपर्णै पुष्करदण्डै पुष्करशसग्गस्तेर्यां पुष्करैश्च सग्गस्तेर्यां तस्मिन् विहायसे अग्निं प्रणीयोपसमाधाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सह्ययञ्चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमभितयेत अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुभन्दे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुष्विधि एतद्दस्म वा आहुः सेण्डिलाः कमग्निं चिनुते सत्रियमग्निं चिन्वाणः संवत्सरं प्रत्यक्षेण कमग्निं चिनुते सावित्रमग्निं चिन्वाणः अमुमादित्यं प्रत्यक्षेण कमग्निं चिनुते नासिकेतमग्निं चिन्वाणः प्राणान् प्रत्यक्षेण कमग्निं चिनुते चातुर्होत्रयमग्निं चिन्वाणः ब्रह्म प्रत्यक्षेण कमग्निं चिनुते वैश्वसुजमग्निं चिन्वाणः शरीरं प्रत्यक्षेण कमग्निं चिनुते उपानुवाक्यमासुमग्निं चिन्वाणः इमान् लोकान् प्रत्यक्षेण कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वाण इति य एवासौ यतश्चामतश्चाव्यतिपाति तमिति यो अग्नेर्मितूया वेधां मिथुनवान् भवति आपो वा अग्नेर्मितूयाः मिथुनवान् भवति य एवं वेधाम् आपो वा इदमासं सलिलमेव स प्रजापतिरेकः पुष्करपर्णे समभवतु तस्यान्तर्मनसि कामः समवर्तताम् इदगुं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेशाभ्यनुक्तां कामस्तदग्रे समवर्तताधि मनसो रेतप्रथमै यदासीतु सतो बन्धुमसति निरविन्दन्नु हृदिप्रतिस्या कवयो मनीषेति उपैनन्तदुपनमति यत्कामो भवति य एवं वेधां सतपोतप्यतां सतपस्तप्त्वा शरीरमधूनुतां तस्य यन्मागुं समासीतु ततोरुणाकेतवो वातरस्यना ऋषयवदतिष्ठन्नु ये नखाः ते वैखानसाः ये वालाः ते वालकिल्याः यो रसः सोपाम् अन्तरतः कूर्मं भूतगुं सर्पन्तं तमब्रवीतुं मम वैत्मग्मागुंसां समभूतु नेत्यब्रवीतुं पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् भूत्वोदतिष्ठतु तमब्रवीतुं त्वं वै पूर्वगुं समभूः त्वमिदं पूर्वः कुरुष्वेति स इत आदायापः अञ्जलिना पुरस्तादुपादधातु एवाह्येवेति तत आदित्य उदतिष्ठतु सा प्राचीदिकु अदारुणकेतुर्दक्षिणतोपादधातु अदारुणकेतुर्दक्षिणत उपादधातु एवाह्यग्न इति ततो वा अग्निरुदतिष्ठतु सा दक्षिणाधिकु अदारुणकेतुः पश्चादुपादधातु एवाहि वायो इति ततो वायुरुदतिष्ठतु सा प्रतीचीदिकु अदारुणकेतुरुत्तरतोपादधातु एवाहीन्द्रेति ततो वा इन्द्रवुदतिष्ठतु सोदीचीदिकु अदारुणकेतुर्मध्य उपादधातु एवाहि पूषन्निधि ततो वै पूषोदतिष्ठतु सेयन्दिकु अदारुणकेतुरुपरिष्ठादुपादधातु एवाहि देवा इति ततो देवमनुष्या पितरः गन्धर्वाप्सरश्चोदिष्ठन्नु गन्धर्वाप्सरश्चोदतिष्ठन्नु सा स्वोर्ध्वाधिको या विप्रुषो विपरापतन्नु ताभ्योऽसुरारक्षागुंसि पिशाचाश्चोदतिष्ठन्नु तस्मात्ते पराभवन् विप्रुड्बोहिते समभवन् तदेशाभ्यनुक्ताम् आपो हयद्बृहतिर्गर्भमायन्नु दक्षं ददाना जनयन्ते स्वयंभुं
तत इमेऽद्यसृज्यन्त सर्गाः अद्यो वा इदगुं समभूः तस्मादिदगुं सर्वं ब्रह्म स्वयं भितिं तस्मादिदगुं सर्वगुं शिथिलमिव ध्रुवमिवा भवतु प्रजापतिर्वा वततु आत्मनात्मानं विदाय तदेवानुप्रविशतु तदेशाभ्यनुक्तां विदाय लोकान् विदाय भूतानि विदाय सर्वा प्रदिशोदिशश्च प्रजापतिप्रथमजारुतस्याम् आत्मनात्मानमपि संविवेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्यां तदेवानुप्रविशति य एवं वेद चतुष्टय्य आपो गृह्णाति चत्वारिव अपागुं रूपाणि मेघो विद्युतु स्तनयुत्नुर्वृष्टिः तान् वेवावरुन्धे आतपतिवर्षा गृह्णाति ताः पुरस्तादुपदधाति एता वै ब्रह्मवच्छस्य आपः मुकत एव ब्रह्मवच्छसमवरुन्धे तस्मान्मुकतो ब्रह्मवच्छसितरः कोऽप्या गृह्णाति ता दक्षिणत उपादधाति ता दक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो दधाति तस्माद्दक्षिणोऽद्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतिष्ठति वहन्तीर्गृह्णाति ता उत्तरत उपादधाति ता उत्तरत उपदधाति ओजसा वा एता वहन्तीरिवोद्गतिरिव आकूजतीरिव धावन्तीः ओज एवास्योत्तरतो दधाति तस्मादुत्तरोद्धवोजस्वितरः सम्भार्या गृह्णाति तामद्य उपदधाति यं वै सम्भार्याः अस्यामेव प्रतिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपादधाति असौ वै पल्वल्याः अमुष्यामेव प्रतिष्ठति दिक्षुपदधाति दिक्षु वा आपः अन्नं वा आपः अद्यो वा अन्नं जायते यदेवाद्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणा केतवो वातरशनां ऋषयो चिन्वन्नु तस्मादारुणकेतुकः तदेशाभ्यनुक्तां केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतदाहि समाहितासो सहस्रदाय समितिं शतसश्चैव सहस्रशश्च प्रतिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद जानुदग्निमुत्तरवेदें खात्वा अपां पूरयति अपागुं सर्वत्वायां पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वा अस्ति यावदेततु यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति अपामेवमेदमवरुन्धे अधो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपस्सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह संचस्करद्धिया इति वायुवस्वारश्मिपतयः लोकं पृणत्यद्रं पृणां यास्तिस्रः इन्द्रघोषावो वसुभिरेवाह्ये पञ्चशतयोपदधाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चिनुते लोकं प्रणया द्वितीयामुपदधाति पञ्चपदा वै विराट् तस्या वा इयं पादः अन्तरिक्षं पादः ध्यो पादः दिशपादः परोरजापादः विराज्येव प्रतिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद अग्निं प्रणीयोपसमाधाय तमभित एत अवीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुस्विधिं अद अस्माहारुणस्वायम्भुवः सावित्तः सर्वोऽग्नित्यननुषङ्गं मन्यामहे नाना वा एतेषां वीर्याणि
कमग्निं चिनुते सत्रियमग्निं चिन्वाणः कमग्निं चिनुते सावित्रमग्निं चिन्वाणः कमग्निं चिनुते नाचिकेतमग्निं चिन्वाणः कमग्निं चिनुते चातुर्होत्रयमग्निं चिन्वाणः कमग्निं चिनुते वैश्वसुजमग्निं चिन्वाणः कमग्निं चिनुते उपानुवाक्यमासुमग्निं चिन्वाणः कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वाण इति वृषा वा अग्निः वृषाणो सग्स्पालयेतु अन्येता आस्य यज्ञः तस्मान्नानुसज्यः सोत्तरवेदसु क्रतुदुषिन्वीताम् उत्तरवेद्याग्निश्चीयते प्रजाकामश्चिन्वीताम् प्राजापत्यो वा एषो अग्निः प्राजापत्या प्रजाः प्रजावान् भवति य एवं वेदां पशुकामश्चिन्वीतां संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञानेऽग्निं चिनुते पशुमान् भवति य एवं वेदां वृष्टिकामश्चिन्वीताम् आपो वै वृष्टिः पर्जन्यो वर्षको भवति य एवं वेदाम् आमयावी चिन्वीताम् आपो वै भेषजं भेषजमेवास्मै करोति सर्वमायुरेति अभिशरगश्चिन्वीतां वज्रो वा आपः वज्रमेव भ्रातृवेभ्यः प्रहरति स्तृणुत येनं तेजस्कामो इशस्कामः ब्रह्मवक्षसकामस्वर्गकामश्चिन्वीताम् एतावद्वा वा आस्ति यावदेततु यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं वरुषति न दावेतु अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सुमोत्रपुरेशं कुर्यातु न निष्ठीवेत् न विवसनस्नायातु गुह्यो वा एषो अग्निः एतस्याग्नेरनतिदाहाय न पुष्करपर्णानि हिरण्यं वादितिष्ठेतु एतस्याग्नेरनभ्यारोहाय न कूर्मस्यास्नीयातु नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निं चिनुते य उचैनमेवं वेधा यमानुकं भुवनाशेषदेमां इन्द्रश्च विश्वे च देवाः यज्ञं च नस्त्वन्वं च प्रजां च आदित्यैरिन्दः सह शेषदातु आदित्यैरिन्दः सगणो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभवजमामुहुः सुखादेन्दुःखनिधनां प्रतिमुञ्चस्व स्वां पुरं मरीषयस्वायम्भुवाः ये शरीराण्यकल्पयन्नु ते ते देहं कल्पयन्तु महजतेक्यास्मतीरिषतु उत्तिष्ठतमाप्स्वप्ताम् उत्तिष्ठतमास्वप्ताम् अग्निमिच्छध्वं भारताः राज्ञः सोमस्य तृप्तासः सूर्येण सयुजोषसः युवा सुवासाः अस्ताचक्रानवद्वारां देवानां पूरयोध्यां तस्यागुं हिरण्मयकोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेदाम् अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुक्कीर्तिं प्रजां ददुः विभ्राजमानागुं हरिणीं यशसा सम्परिवृतां पुरगुं हिरण्मयीं ब्रह्मां विवेशा पराजितां पराङ्गेत्यज्यामयीं पराङ्गेत्यनासिकीं यः चामुत्र चान्वेतीं विद्वान् देवासुरानुभयानुं यत्कुमारी मन्त्रयते यद्योषिद्यत्प्रतिव्रताम् अरिष्ठै यत्किञ्चित् क्रियते अग्निस्तदनुवेदति असुतासस्सुतासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माश्च ऋषिभिरधात् पृश्निभिम् अपेतवेतभिसर्पतातः एतस्तपराणाये च नूतनाः
अहोभिरद्भिरक्तुभिर्व्यक्तं यमो ददात्तवसानमस्मै नृमणन्तनृपात्वर्यः अकृष्ठाये च कृष्टजाः कुमारीषु कनीनीषु जारिनीषु शये हिताः रेतपीता आण्डपीताः अंगारेषु शये हुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्म विलभं पितॄणाञ्च यमस्य च वरुणस्याश्विनोरग्नेः मरुताञ्च विहायसां कामप्रयवनं मे अस्तु सह्येवास्मि सनातनः इति नागो ब्रह्मिश्रवो रायोधनं पुत्रो नापो देवीरिहाहिता विशीर्ष्णीं गृध्रशीर्ष्णीं च अपेतो निरऋतिगुम् अधः परिबाधग्श्वेतकुक्षं निजगघुं सबलोदरं सतान्वाच्यायया सह अग्नेनासय सन्दृशः एषा सूये बुभुक्षां मन्यं कृत्याञ्च धीधिरे तदेन किगुं सुकावताम् अग्नेनासय सन्दृशः पर्जन्याय प्रगायतां दिवस्पुत्राय मीढुषे स नो यवसमिच्छतु इदं वशः पर्जन्याय स्वराजे रुदो अस्त्वन्तरं तद्युयोतां मयो भूर्वातो विश्वकृष्णयः सन्त्वस्मे सुविप्पलावोषधीर्देवगोपाः यो गर्भमोषधीनां गवां कृणोत्यर्वतां पर्जन्यपुरुषीणां पुनर्मामयित्विन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितुमां पुनर्द्रविणमयितुमां यन्मेद्यरेतपृथिवीमस्कानो यदोषधीरप्यसरद्यदापः यदन्तत्पुनराधदे दीर्घायुत्वाय वक्षसे यन्मे रेतप्रशिष्यते यन्न आजायते पुनः तेन माममृतं कुरु तेन सुप्रजसं कुरु अद्य स्थिरोदा जायतां तव वैश्रवणः सदा तिरोदेहि सपत्नान्नः ये अपोष्णन्ति केचन त्वास्त्रीं मायां वै श्रवणः रदगुं सहस्रबन्धुरं पुरश्चक्रगुं सहस्राश्वम् आस्तायायाहिनो बलिं यस्मै भूतानि बलिमावहन्ति धनं गावो हस्तिहिरण्यमस्वान् असामसुमतौ यज्ञियस्यां श्रियं बिभ्रतोन्नमुखीं विराजं सुदर्शने चक्रौञ्चे च मैनागे च महागिरौ शतद्वाट्टारगमन्तां सगुंहार्यन्नगरं तवाम् इति मन्त्राः कल्पोतवोर्ध्वं यदि बलिगुं हरेतु हिरण्यनाभये वितुदये कौबेरायायं बलिः सर्वभूताधिपतये नम इति अध बलिगुं हृत्वोपतिष्ठेतां क्षत्रं क्षत्रं वै श्रवणः ब्रह्मणा वयग्गस्मः नमस्ते अस्तु मामायुगुंसीः अस्मात् प्रविश्यान्नमद्धीतिम् अथ तमग्निमादधीतां यस्मिन्ने तत्कर्म प्रयुञ्जीतां तिरोधा भुवः तिरोधा स्वः तिरोधा भूद्भुवः सर्वेषां लोकानामाधिपत्ये सीदेति अतमग्निमिन्दीतां यस्मिन्ने तत्कर्म प्रयुञ्जीतां तिरोधा भू स्वाहा तिरोधा भुव स्वाहा तिरोधा स्व स्वाहा तिरोधा भूद्भुव स्व स्वाहा यस्मिन्नस्य काले सर्वा आहुतिर्होता भवेयुः अपि ब्राह्मणमुखीनाः तस्मिन्नह्नः काले प्रयुञ्जीतां परस्वप्तजनाद्वेपि मास्म प्रमाद्यन्तमाध्यापयेतु सर्वार्धाः सिद्ध्यन्ते य एवं वेदां क्षुद्यन्यतमजानतां सर्वार्धान सिद्ध्यन्ते यस्ते विघातुको भ्राता ममान्तर्हृदये स्थितः तस्मा इममग्रपिण्डं जुहोमि समेद्दान्मा विवधीतु मयि स्वाहा राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः
केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतदाहि समाहितासो सहस्रधायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती मादेव्योमसन्दृशीं संवत्सरमेतद्व्रतञ्चरेतु द्यौवामासौ नियमः समासेन तस्मिन्नियमविशेषाः त्रिसवणमुदकोपस्पर्शी चतुर्दकालपाणवक्षस्यातु अहरहर्वा भैक्षमस्नीयातु औदुम्बरीभिः समिद्भिरग्निं परिचरेतु पुनर्मामयत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिर्द्विक्कार्यं कुर्वीताम् असञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणायेतिव्रतहोमाः प्रवर्ग्यवदादेशः अरुणाक्काण्डऋषयः अरण्ये धीरन् भद्रं कर्णेभिर्विदित्वे जपित्वा भद्रं कर्णेभिर्विदित्वे जपित्वा महानाम्नीभिरुदकगुं सग्गस्पर्शां तमाचार्यो दध्यातुं शिवानस्यन्तमेत्योषधीरा लभते सुमृडीकेति भूमिम् एवमपवर्गे धेनुर्दक्षिणां खगुं संवासक्षक्षौमम् अन्यद्वा शुक्लं यदा शक्तिवाम् एवग्स्वाद्याय धर्मेण अरण्ये धीयीतां तपस्वी पुण्यो भवति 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 ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैर्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्तिः शान्तिः शान्तिः।